हरिः अञ्जन्कृधरं मतेनाङ्घ्रतमग्ने मधुमत्पिन्वमानः वाजीमहनुवाजिनं जातवेदो देवानां वक्षिप्रियमासधस्थम् घृतेनाञ्जन्सम्पथो देवयानां प्रजाननुवाच्यप्येतु देवान् अनुत्वा सप्ते प्रतिशः सचन्ताग्स्वधामस्मै यजमानाय धेहि ईड्यश्चासि वन्द्यश्च वाजिन्नाशुश्चासि मेध्यश्च सप्ते अग्निष्ट्वा देवैर्वसुभिः सजोषाः प्रीतं वह्निं वहतु जातवेदाः तीर्णं बर्हिः सुष्टरीमायुषानोरुपृथुप्रथमानं पृथिव्याम् देवेभिर्युक्तमदितिः सजोषास्योऽलं कृण्वानासुभिते दधातु एता उवस्वभगा विश्वरूपा विपक्षोऽभिश्रयमाणा उदातैः ऋष्वासतीः कवशशुम्भमानाद्वारो देवेः सुप्रायणा भवन्तु अन्तरा मित्रावरुणा चरन्ति मुखैर्यज्ञानामभिसंविधाने उषा सा वागुं सुहिरण्ये सुशिल्पे ऋतस्य योना विहसादयामि प्रथमा वागौ सरथिना सुवर्णा देवौ पश्यन्तौ भुवनानि विश्वा अपि प्रयञ्चादना वामिमाना होतारा ज्योतिः प्रदिशा दिशन्ता आदित्यैर्नो भारदेवस्तु यज्ञगुं सरस्वती सह रुद्रैर्न आवीर इडोपहोता वसुभिः सजोषा यज्ञं नो देवीरमृतेषु धत्ता पष्टा वीरं देवकामञ्जजानत्वष्टरर्मा जायत आशुरश्वः वष्टेदं विश्वं भुवनं जजान बहो कर्तारमिह यक्षि होतः अश्वाघृतेनत्मन्यासमक्त उपदेवागुंरदृशः पाथयेतु वनस्पतिर्देवलोकं प्रजानं नग्निना हव्यास्पधितानि वक्षत प्रजापतेस्तपसा वावृधानः सद्यो जातो दधिषे यज्ञमग्ने स्वाहा कृतेन हविषा पुरोगाहि साध्याः विनदन्तु देवाः मयि मेधां मेधां मयि मयि मेधां मयि मयि मेधां मयि मयि मेधा अमृतेनावृतां पुरीं तस्मै आयुर्कीर्तिं प्रजां ददोः फाल्गुणे मासि पूर्णायाम् उत्तरक्षेन्द्रुप सरे गोविन्दराजो भगवान् प्रादुराशीर्महामुने
श्री वेंकटनिवासाय श्रीनिवासाय मंगलम्। ఎదుటను నాడు వీడే ఈ బాలుడు, ఎదుటను నాడు వీడే ఈ బాలుడు, బాలుడు మది తెలియము ఏ మరులో కని, ఎదుటకు నాడు వీడే ఈ బాలుడు, మది తెలియము ఏ మరులో కని, ఎదుటకు నాడు వీడే ఈ బాలుడు, మది తెలియ
Thank you.
సదా వెంకటేశం స్మరామి స్మరామి హరే వెంకటేశ ప్రసీద ప్రసీద ప్రియం వెంకటేశ ప్రయచ్చ ప్రయచ్చ